कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते एकादश स्कन्धे अथ षष्ठोऽध्यायः। श्रीशुक उवाच अथ ब्रह्मात्मजेर्देवै प्रजेशैरावृतोऽभ्यगात् भवश्च भूतभव्येशो ययो भूतगणैर्वृतः। इन्द्रो मरुद्भिर्भगवान् आदित्यावशवोऽस्मिनौ ऋभवो गिरशो रुद्रा विश्वे साद्याश्च देवताः गन्धर्वाप्सरसो नागा सिद्धचारणगुह्यका ऋषय पितरश्चैव सविद्याधरकिन्नरा द्वारकामुपसंजग्मुः सर्वे कृष्णदृक्षवः वपुषा येन भगवान् नरलोकमनोरमः यशोवितेने लोकेषु सर्वलोकमलापहं तस्यां विभ्राजमानायां समृद्धायां हृदिभिः व्यचक्षता वितप्ताक्षा कृष्णमद्भुतदर्शनं स्वर्गोद्याने पगैर्माल्यै छादयन्तो यदुत्तमं ग्रीविष्यद्रपदार्थाभिस्तुष्टुर्जगदीश्वरम्। देवा ऊचुः नताश्मते नाथ पदारविन्दं बुद्धीन्द्रियप्राणमनोवचोभिः यच्चिन्त्यतेऽन्तर्हृद्भावयुक्ते मुमुक्षुभिः कर्ममयोरुपाशात् त्वं मायया त्रिगुणयात्मनि दुर्विभाव्यं व्यक्तं सजस्यवसिलुम्पसि तद्गुणस्थः नेतैर्भवानजितकर्मभिरज्यते वै यत्स्वे सुखे व्यवहितेभिरतो न वद्यः शुद्धिर्नृणां न तु तथेड्यदुराशयानां विद्याश्रुताध्ययनदानतपक्रियाभिः सत्त्वात्मनां ऋषवते यशसि प्रवद्ध सत्श्रद्धया श्रवणसंहृतया यथा स्यात् शान्यस्तवाङ्घ्रिरशुभाशय धूमकेतुः क्षेमाययो मुनिभिरार्धहृदोह्यमानः या सात्वतै समविभूतय आत्मवद्भिर्व्यूहेर्चितः श्रवणसस्वरते क्रमाय यश्चिन्त्यते प्रयतपाणिभिरद्वराग्नौ त्रय्यानिरुक्तविधिनेशः विर्गृहीत्वा अध्यात्मयोग उत योगिविरात्ममायां जिज्ञासुभिः परमभागवतैः परिष्टः पर्युष्टया तव विभो वनमालयेयं संस्पर्धिनी भगवती प्रतिपत्निवश्री यशो प्रणीतममुयार्हणमाददन्नो भूया सदाङ्घ्रिरशुभाशय धूमकेतुः केतुस्त्रिविक्रमयुतस्त्रिपतत्पताको यस्ते भयाभयकरो सुरदेवचम्बो स्वर्गाय साधुसुखिलेष्वतराय भूमन् पादपुनातु भगवन् भजतामघं नश्योतगाव इव यस्य वशे भवन्ति ब्रह्मादयस्तनुभृतो मिथुरर्द्यमाना कालस्य ते प्रकृतिपूरशयो परस्य सम्नस्तनोतु चरणपुरुषोत्तमस्य अस्यासि हेतुरुदयस्थितिसंयमानाम् अव्यक्तजीवमहतामपि कालमाहु सोऽयं तृणाभिरखिलापचये प्रवृत्त कालो गभीररयोत्तमपुरुषस्त्वं त्वत्तपमांसमधिगम्य यया स्ववीर्यं धत्ते महान्तमिव गर्वममोघवीर्यः सोऽयं तयानुगत आत्मन आण्डकोशं
हेमं ससर्ज बहिरावरणैरुपेतम् तस्तस्तुखश्च जगतश्च भवानधीशो यन्माययोत्थ गुणविक्रययोपनीतान् अर्थाञ्जुसन्नपृषि कपतेन लिप्तो येन्येष्वतः परिहृतादपि विव्यति स्म स्मायावलोकलवदर्शितभावहारी भ्रूमण्डलप्रहितशौरतमन्त्रशौण्डैः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितुं करणेन बिभ्यः दिव्यस्तवामृतकथोदवहास्त्रिलोक्या पादावनेजशरितशमलानि हन्तुम् आनुश्रवं श्रुतिविरङ्गजमङ्गशङ्गैस्तीर्थद्वयं शुचिसदस्त उपस्पृशन्ति वादरायणिरुवाच इत्यभिष्टूय विबुधैः शेषशतधृतिर्हरिम् अभ्यभाषत गोविन्दं प्रणम्याम्बरमाश्रितः ब्रह्मोवाच भूमेर्भारावताराय पुरा विज्ञापितप्रभो तमस्माभिरशेषात्मस्तत्तथैवोपपादितं धर्मस्य स्थापितः सत्सु सत्यसन्देषु वै त्वया कीर्तिश्च दिक्षु विक्षिप्ता सर्वलोकमलापः अवतीर्य यदोर्वंशे बिभ्रद्रूपमनुत्तमं कर्माण्यदामवृत्तानि हिताय जगतोर्कृथा यानि ते चरितानीश मनुष्या साधव कलौ शृण्वन्तः कीर्तयन्तश्च तरिष्यन्तञ्जशातमः यद्वंशेऽवतीर्णस्य भवतः पुरुषोत्तम सरच्छतं व्यतीयाय पञ्चविंशाधिकं प्रभो नाधुना तेऽखिलाधार देवकार्यावशेषितं कुलं च विप्रशापेन नष्टप्रायमभूदिदं ततस्वधाम परमं विशस्व यदि मन्यसे संलोकान् लोकपालान्नः पाहि वैकुण्ठकिङ्करान् श्रीभगवानुवाच अवधारितमेतन्मे यदार्थ विबुधेश्वर कृतं व कार्यमखिलं भूमेर्भारोऽवतारितः तदिदं यादवकुलं वीरशौर्यश्रियोद्धतं लोकं जिग्धछत्रुद्धं मे वेलयेव महार्णवः यद्यशृङ्हृतदप्तानां यदूनां विपुलं कुलं गतास्मनेन लोकोऽयम् उद्वेलेन विनिङ्क्षति इदानीं नाश आरब्धः कुलस्य द्विजशापतः यास्यामि भवनं ब्रह्मन् एतदन्ते तवानघ श्रीशुक उवाच इत्युक्तो लोकनाथेन स्वयंभू प्रणिपत्यतं सह देवगणैर्देवः स्वधाम समपद्यत अथ तस्यां महोत्पातान् द्वारवत्यां समुत्थितान् विलोक्य भगवान्नाह यदुवृद्धान् समागतान् श्रीभगवान् उवाच एते वै समहोत्पाता व्युत्तिष्ठन्तिह सर्वतः शापस्य न कुलस्यासीत् ब्राह्मणेभ्यो दुरत्ययः नवस्तव्यं ह्यास्माभिर्जिजीविषुभिरार्यकाः प्रभासं सुमहत्पुण्यं यास्यामोऽद्यैवमाचिरं यत्र स्नात्वा दक्षशापात् गृहीतो यक्ष्मणो दुरात् विमुक्त किल विषात् सद्यो भेजे भूय कलोदयम् वयं च तस्मिन्नाप्लुत्य तर्पयित्वा प्रतिंशुरान् भोजयित्वोषिजो विप्रान् नानागुणवतान्धसा तेषु दानानि पात्रेषु श्रद्धयोक्त्वा महान्ति वै व्रजनानि तरिष्यामो दानैर्नोभिर्वार्णवम् श्रीशुक उवाच एवं भगवतादिष्टा यादवा कुलनन्दन गन्तुं कृतधियस्तीर्थं चन्दनान् समयूयुजन् तन्निरीक्षोधवो राजन् श्रुत्वा भगवतोदितं दृष्ट्वारिष्टानि घोराणि नित्यं कृष्णमनोरथः विवक्त उपसंगम्य जगदामीश्वरेश्वरं प्रणम्य शिरसा पादौ प्राञ्जलिस्तमभाषत उद्धव उवाच देवदेवेश योगेश
पुण्यश्रवणकीर्तन संह्येतत्कुलं नूनं लोकं संत्यक्षते भवान् विप्रशापं समर्थोऽपि प्रत्यहन्न यदीश्वरः नाहं तवाङ्घ्रिकमलं क्षणार्धमपि केशव त्यक्तुं समुत्सहेनाथ स्वधाम नय मामपि तव विक्रीडितं कृष्ण नृणां परममङ्गलं कर्णपीयूषमास्वाद्य त्यजन्त्यन्त्यं स्पृहां जनः शय्यासनाटनस्थान स्नानक्रीडाशनादिषु कथं त्वां प्रिय आत्मानं वयं भक्त्यास्त्यजेमहि त्वयोपभुक्तसद्गन्ध वाशोऽलङ्कारचर्चिताः उच्छिष्टभोजिनो दासास्तव मायां जयेमहि वातरशनायर्षयः श्रमणा ऊर्ध्वमन्थिनः ब्रह्माख्यं धाम ते यान्ति शान्तासन्न्यासिनो मलाः द्वयं त्विहमहायोगिन् भ्रमन्तः कर्मवर्त्मषु तद्वार्तया तरिष्यामस्तावकैर्दुस्तरं तमः स्मरन्तः कीर्तयन्तस्ते कृतानि गदितानि च गत्युत्स्मिते क्षणक्खेली यन्नलोकविडम्बनं श्रीशुक उवाच एवं विज्ञापितो राजन् भगवान् देवकीसुतः एकान्तिनं प्रियं भृत्यम् उद्धवं समभाषत। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां सहितायाम् एकादश स्कन्धे षष्ठोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।